हरे कृष्णा नारायण कवचम श्रीमद् भागवतम ओम हरिर्विदध्यान् मम सर्वरक्षां न्यष्टांग्रि पद्मपदकेन्द्र पृष्ठे दरारि चर्मासि गदेषु चाप पाशान् ददाणोष्ट गुणोष्ट बाहु जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो घनेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु वामनो व्यात् त्रिविक्रमकेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्नरसिंहो असुरयूतपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतंश्च गर्भा रक्षत्वसौ माध्वनियज्ञकल्पः स्वदं श्रयोणी तदरो वराहः रामोद्रिकूटे श्वतविप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मात् अखिलात् प्रमादान् नारायण पातु नरश्च हासात् दत्तस्त्वयोगात् अथ योगनाथः पायात् गुणेश कपिल कर्म बन्धात् सनत् कुमारो वतु कामदेवा दयाशीषा मां पतिदेव हेलनात् देवर्षिवर्य पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरीर्भगवान् पात्वपद्यात् द्वन्द्वाद्भयातृशभो निर्जितात्मा यज्ञश्च लोकात् अवतात् जनान्तात् बलो गणात् क्रोधवशात् हीन्द्रः द्वैपायनो भगवान् अप्रबोधात् बुद्धस्तु पाषण्डगण प्रमादात् कल्की कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्दासङ्गवमातवेणुः नारायण प्राण उदात शक्ते मध्यं दिने विष्णुरीन्द्रपाणिः देवो पराणे मधुहोग्रदण्वा सायं त्रिधामावतु माधवो मां दोषे ऋषिकेश उतार्धरात्रे निशीत एको अवतु पद्मनाभः श्रीवत्सदामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत् प्रयुक्तं दण्डक्ति दण्डद्यरिसैन्यमाशु कक्षं यतावात सकोहुताशः गदे शनिस्पर्शन विस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यचित प्रियासि कुष्माण्डवैनायक यक्ष रक्षो भूतगृहां शूर्णय चूर्णयारीन्
प्रेतमात्र पिशाच विप्रग्रह घोर दृष्टिन दरेन्द्र विद्रावय कृष्ण पूरितो भीमास्वनोरे हृदयानि कंपयन् त्वं दिग्मदारासि वरारि सैन्यम् ईश प्रयुक्तो मम चिन्दि चिन्दि चक्षुंषि चर्माण् शतचन्द्रचादय द्विषामगुणां हर पापचक्षुषाम् यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च शरीश्रुपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो मोभ्य एव च सर्वाणि एतानि भगवन्नामरूपाणुकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयप्रदीपकाः गरुडो भगवान् स्तोत्र स्तोभश्चन्दोमय प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्षेन स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयाणायुधानिनः बुद्धीन्द्रियमनप्राणान् पान्तु पार्षदभूषणाः यता हि भगवान् एव वस्तुतः सदा सच्चयत् सत्येनानेन न सर्वे यान्तु नाशम् उपद्रवाः यतैकात्म्यानुभावानां विकल्परहित स्वयं भूषणायुधलिङ्गाख्या दत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षु त्वमद समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः हरे कृष्णा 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 हरे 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 रामा रामा